हरि ओम गजाननं भूतगणादिसेवितं कपितजम्बोफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं। नमो नमः। प्रिय छात्राः, अहं सुशील कुमार तिवारी ब्रजभूषण संस्कृत महाविद्यालये पाठयामि। अद्य बहु हर्षस्य विषयो अस्ति यत् संस्कृत दिवसस्य अवसरे संस्कृत भाषायाः महत्त्वं किञ्चित् वच्मि। संस्कृत दिवसस्य प्रतिवर्षे श्रावण पूर्णिमायाम् एव मन्यन्ते जनाः। अस्मिन् दिवसे एव संस्कृत वेदारम्भ उपाक्रम इत्यादि महत्वपूर्ण कार्यक्रमः विद्वज्जनाः मन्यन्ते। अद्य दिनेव आरभ्य शिक्षाया प्रारम्भः संजायते। पौषमासपर्यन्तं गुरुकुले छात्राः पठन्ति च। प्राचीन कालात् एव ऋषि परंपराः दृष्ट्या संस्कृत भाषायाः अत्यंत गौरवशाली संजातः। अधुना संपूर्ण विश्वे संस्कृत दिवसस्य रूपेण सप्ताहपर्यन्तं मन्यन्ते जनाः। सर्वप्रथमं संस्कृत भाषायाः महत्त्वं, कथं संस्कृत भाषायाः ज्ञानम् आवश्यकं वर्तते, एतत् विषये अहं साम्प्रतं प्रस्तौमि। संस्कृत परिष्कृता व्याकरणसम्बन्धी दोषादिरहिता भाषा संस्कृत भाषा इति निगद्यते। इयं भाषा देवभाषा गिर्वाङ्वाणिः आदिः शब्दैः सम्बोध्यन्ते जनाः। अस्माकं संस्कृतभाषा विश्वस्य सर्वासु भाषासु प्राचीनतमा सर्वोत्तमसाहित्य संयुक्ता च अस्ति। यस्याः भाषायाः उपयोगिता एतस्मात् कारणात् अपि वर्तते यत् एषा एव सा भाषा अस्ति यत् सर्वासां भारतीयानाम् आर्यभाषायाम् उत्पत्ति बभूव। इयम् एतासां सर्वासां भाषाणां जननी, अतः सर्वासा भाषाणां मूलस्वरूपं ज्ञानाय एतस्याः आवश्यकता भवति। ज्ञानाय तस्य आवश्यकता भवति। संस्कृत भाषायां सकल ज्ञान विज्ञानस्य विषयाणां रचना विद्यते। अस्यां भाषायाम् एव चत्वारो वेदाः सन्ति, ये विश्व वाङ्मये सर्वप्राचीन ग्रन्थाः निबध्यन्ते। वेदेषु नराणां कर्तव्याकर्तव्यस्य सम्यक्तया निर्धारणम् अस्ति।
लौकिक संस्कृत साहित्ये महर्षिः वाल्मीकिः आदिकविः अस्ति। रामायणस्य रचना विश्वसाहित्ये अपूर्वा घटना विद्यते। तदनन्तरं महर्षि वेदव्यासस्य विरचितस्य महाभारतस्य स्थानम् आगच्छन्ति। ततः कौटिल्यसदृशाः अर्थशास्त्रकाराः निबध्नन्ते। पुनः भाष, कालिदास, अश्वघोष, भवभूति आदिषु सुबन्धु, बाण, जयदेव प्रभृतयोः महाकवयोः नाटककाराश्च पुरतः समायान्ति। एतदर्थं संस्कृतभाषायाः विश्ववाङ्मये अत्यधिकं महत्वपूर्णं स्थानं विद्यते। सर्वे जानन्ति एव ज्ञानविज्ञानरूपेण सम्यक्तया ज्ञानस्य आवश्यकता इति उपनिषद इत्यादि ज्ञानस्य आवश्यकता वर्तते। एषा संस्कृतभाषा भारतस्य प्राणभूता भाषा अस्ति। एषा एव स्मारतं भारतवर्षस्य एव सूत्रे बान्धन्ति जनाः। यदि उत्तरदेशस्य अस्माकं देशस्य प्राचीनसंस्कृतेः रक्षाः आवश्यकं तर्हि गीर्वाणवाण्याः प्रचारः आवश्यकम्। अधुनापि संस्कृतस्य अध्ययनम् आवश्यकं च। अतः खलु इयं न भारतस्य भाषा अपितु विश्वस्यपि इयं महत्वपूर्णभाषा विद्यते। अतः खलु इयं न केवल भारतस्य भाषा अस्ति, अन्तर्राष्ट्रीयभाषा अपि विद्यते। किन्तु इदानीं वर्तमानकाले संस्कृतस्य प्रचारः सम्यक् न वर्तते। इदानीं सा एव संस्कृतभाषा या मृता इति कथ्यते जनाः, स एवं प्राचीनां सभ्यतां संस्कृतिं च सम्यक् ज्ञातुं जनाः नियत एव संस्कृतपदेषु संस्कृतस्य प्राचीनपुस्तकानां सुलभ संस्कारस्य प्रकाशनमपि परम आवश्यकं विद्यते। सुलभ संस्कारणं विना ग्रन्थरत्नापि वृत्तरचनापि लोकप्रियतमाः विख्यातिं च न प्राप्नुवन्ति। भगवन्तो वेदाः अस्माकं धर्मस्य मूलमस्ति सन्ति। उक्तं च वेदेऽखिलो धर्ममूलम् इति। किन्तु तेषां सुलभ संस्कारेण विना बहवो जनाः तान् द्रष्टुं न पठितुं च अपि असमर्थाः सन्ति। न केवलं भारतवर्षे अपितु देवभाषया प्रचारः अवश्यमेव कर्तव्या इति कामनाः कुर्यात्। अस्माकं गौरव रक्षणाय एतस्य प्रचारः प्रसारश्च सर्वैरपि कर्तव्याः। ग्रन्थान्पि भवन्तो वेदाः अस्माकं धर्मस्य मूलं भवति। एकं च वेदेः एते वेदानां च अपि कोऽयं वेदाः तत्रो च विद्यन्ते ज्ञायन्ते लभ्यन्ते धर्मादिषु पुरुषार्थाः। एभिरिति वेदाः ज्ञानरथकाय विद्या
प्रत्यक्षेण अनुमित्या च अस्तु आयतो न विद्यते एवं निन्दन्ति वेदेन तस्माद् वेदस्य वेदताः प्रियमा कृणु देवेषु प्रियं रासु मा कृणुः प्रियं सर्वस्य पश्यतः उत सूत्रः उतार्येः ब्रह्मचर्येण तपसा देवा मृत्युपाघ्नत इंद्रिणी किंतु इदानीं वर्तमान काले संस्कृतस्य प्रचारः सम्यक् न वर्तते। इदानीं सा एव संस्कृत भाषा मृता इति कथ्यते। ये संस्कृत अनुरागिणः जनाः सन्ति, विद्वांसः सन्ति, तेपि स्वकीयं पुत्रं पुत्र्याः कन्याश्च नैव पाठ्यन्ते। सम्यक् सरलतया रचना आवश्यकं वर्तते। सरलतया संस्कृत भाषा प्रचारस्य आवश्यकं वर्तते। केन प्रकारेण जनाकर्षणं जनाय महत्वरूपेण प्रचार प्रसारं भवितुमर्हति। कथं विद्या प्रचार प्रसारा एव आवश्यकं वर्तते। यदा भारतीय सरकार ये सन्ति सर्वकारः तेपि संस्कृतेपि अनुगारिणः सन्ति। साम्प्रतं विद्या धनं सधनं प्रधानम् अपूर्वः कोऽपि कोशोऽयं विद्यते तव भारती व्ययतो वृद्धिमायाति क्षयम् आयाति सञ्चयात्। विद्या धनस्य इमपि विशेषता यदीदं धनं न केनापि चोर्यति शक्यते क्रूरोऽपि कोऽपि निरपतिः विद्याधनं हर्तुं न भवति। अतः संस्कृत विद्या प्रचार प्रसारं करणीयं सर्वेषां मिलित्वा शपथरूपेण संस्कृत भाषायाः सम्पूर्ण विश्वे प्रथम भाषारूपेण केन प्रकारेण स्थानं प्राप्नुवन्ति एतदर्थं प्रयासो विधेयः। संस्कृत